श्री वेंकटेश विजयार्य सप्त विभक्ति स्तोत्रम् श्री श्रीवेङ्कटाद्रिधाम भूमा भूमाप्रियः कृपासीमा निरवधिकनित्यमहिमा भवतु जयी प्रणतदर्शितप्रेम जय जनताविमलीकृतिसफलीकृतसकलमङ्गलाकार विजयी भवा विजयी भवा विजयी भवा वेङ्कटाचलादीश कमनीयमन्दहसितं मन्दहसितं कञ्चनकन्दर्पकोटिलावण्यम् पश्येयमञ्जनाद्रौ पुंसाम् पूर्वतनपुण्यपरिपाकम् मरकतमे च करुचिना मदनाज्ञागन्धिमध्यहृदयेन मौलि महसा केनापि वासितं ज्ञेयम् पत्यै नमो वृषाद्रे करयुगपरिकर्मशङ्खचक्राय इतरकरकमलयुगलीदर्शितकटिबन्धदानमुद्राय सुघटललाटात् सुमङ्गलापाङ्गात् स्मितरुचिफुल्लकपोलादपरो न परोऽस्थिवेङ्कटादृशात् सर्वाभरणभूषितदिव्या वयवस्य वेङ्कटाद्रिपते पल्लवपुष्पविभूषितकल्पतरोश्चापिकाभिदा दृष्ट्वा लक्ष्मीलितपदाम्बुजलाक्षारसरञ्जितायतोरस्के श्रीवेङ्कटाद्रिनाथे मम नित्यमर्पितो भारः आर्यावृत्तसमेता सप्तविभक्तिवृषाद्रिनाथस्य वादीन्द्रविखृदाख्यैरायै रचिता जयत्वयं सततम् इति श्रीवेङ्कटेशविजयार्यसप्तविभक्तिस्तोत्रम् सम्पूर्णम्